शिक्षा पाठ्यक्रमे विद्यमाने पंचमे पाठे यः सन्धिभागः अस्ति तं वयम् अवगच्छामः। तत्र अस्ति पूर्वसवर्णसन्धिः। पूर्वं वयं परसवर्णसन्धिं पठितवन्तः स्मः। परसवर्णः नाम परवर्णस्य यः सवर्णः भविष्यति, यत्र साम्यं भविष्यति तादृशम् अक्षरम् इति। तथा अत्र पूर्ववर्णस्य सवर्णः भविष्यति इति तात्पर्यम्। अत्र वयम् उदाहरणं पश्यामः। पूर्ववर्णे यदि वर्गीयव्यञ्जनं यदि तृतीयवर्णः अस्ति, इत्युक्ते कवर्गस्य गकारः, चवर्गस्य जकारः, टवर्गस्य डकारः, तवर्गस्य दकारः, पवर्गस्य बकारः, एवं यदि तृतीयवर्णः अस्ति, तदनन्तरं यदि परवर्णे हकारः अस्ति तर्हि तत्र चतुर्थवर्णः भवति। कस्य स्थाने? परवर्णस्य स्थाने भवति। इत्युक्ते पूर्ववर्णस्य एव सवर्णः भविष्यति, किन्तु एतस्य स्थाने भवति। नाम इदानीं तत्र सामान्यतया तात्पर्यमेवमस्ति यत् चतुर्थवर्णः भवति। अत्र पश्यामः वाक् इति अस्ति। वाग् इति तृतीयवर्णः अस्ति। अनन्तरं हरति इत्यत्र हकारः अस्ति, परे हकारः अस्ति। अतः अत्र पूर्ववर्णस्य गकारस्य सवर्णः नाम घकारः इति चतुर्थवर्णः अस्ति, अत्र भवति। किन्तु कस्य स्थाने भवति? हकारस्य स्थाने भवति। अत्र विकल्पः अपि भवति। एषः सन्धि विकल्पेन भवति। इत्युक्ते पूर्ववत् तिष्ठति, हकारः अपि तिष्ठति, घकारः अपि तिष्ठति। तदा रूपमेवं भवति वाग्हरति वाग्घरति इति रूपद्वयं सम्भवति। इदानीं वयं पुस्तके विद्यमानम् उदाहरणं पठित्वा एतं सन्धिम् अवगच्छामः। पुस्तके पूर्वसवर्णसन्धेः उदाहरणमस्ति वाग्हरति वाग्घरति इति। अत्र हकारस्य स्थाने पूर्ववर्णस्य गकारस्य सवर्णः घकारः इति जातः अस्ति। एवमेव षड्हया इति अस्ति। आरम्भे षड् इत्यत्र तृतीयवर्णः अस्ति, तदनन्तरं हकारः अस्ति। अतः अत्र हकारस्य स्थाने पूर्ववर्णस्य डकारस्य ढकारः इति सवर्णः जातः अस्ति। षड्ढया इति जातमस्ति। तद् हितम् आरम्भ अक्षरं दकारः अस्ति, तदनन्तरं हकारः अस्ति। अतः पूर्ववर्णस्य दकारस्य सवर्णः धकारः इति हकारस्य स्थाने जातमस्ति। अतः तद् हितं तद्धितम् इति अस्ति। अब हविः अत्रापि तृतीयवर्णस्य सवर्णः चतुर्थवर्णः जातः अस्ति हकारस्य स्थाने। अब्भविः इति जातमस्ति। एतत् हिः अत्र तृतीयवर्णः दकारः अस्ति, तदनन्तरं हकारः अस्ति। अतः तृतीयवर्णस्य सवर्णः दकारस्य सवर्णः धकारः इति हकारस्य स्थाने भवति। तदा एतद्धि इति रूपं भवति। अत्र सर्वत्र अपि विकल्पः भवति। वाग्हरति वाग्घरति इति रूपद्वयं भवति। षड्ढया षड्ढया, तद्धितं तद्धितम्, अब्भविः अब्भविः, एतद्धि एतद्धि इति रूपद्वयमपि अत्र सम्भवति। पुस्तके अग्रे छत्वसन्धिः इति अस्ति। वयम् अत्र अवगच्छामः। यथा छत्वम् इति अस्ति, इत्युक्ते अत्र छकारः भवति, परिवर्तितम् अक्षरं छकारः भवति। यदि पूर्ववर्णे
प्रथमव्यञ्जनं भवति, परवर्णे शकारः भवति। यदि प्रथमव्यञ्जनस्य अनन्तरं शकारः अस्ति तर्हि एतस्य शकारस्य स्थाने छकारः भवति। अत्र यः छकारः भवति अत्र विकल्पेन भवति, इत्युक्ते यदि न भवति तर्हि पूर्ववत् शकारः अपि भवति, यदि परिवर्तनं भवति तर्हि छकारः भवति। एतस्य एव कारणेन एतस्य नाम छत्वसन्धिः इति अस्ति। छकारः भवति इति कारणेन छत्वसन्धिः। अत्र उदाहरणमस्ति वाक्। ककारः इति प्रथमम् अक्षरमस्ति, प्रथमं व्यञ्जनमस्ति, वर्गीयव्यञ्जनमस्ति। तदनन्तरं शरः इत्यत्र शकारः अस्ति। इदानीं प्रथमव्यञ्जनस्य अनन्तरं यदि शकारः आगच्छति तर्हि तस्य विकल्पेन शकारः अथवा छकारः भवति। तदा रूपमेवं भवति वाक्शरः, वाक्छरः इति रूपद्वयं भवति। वाक्शरः अथवा वाक्क्षरः। अत्र यदा एवम् उदाहरणं भवति तद् शिवः, तदा अत्र एषः यः दकारः अस्ति एतस्य दकारस्य यदा वयं श्चुत्वसन्धिं पठितवन्तः, श्चुत्वसन्धौ यदा तवर्गस्य अनन्तरं शकारस्य अथवा चवर्गस्य योगः भवति तदा श्चुत्वं भवति इति वयं ज्ञातवन्तः। तथा अत्र आरम्भे अत्र श्चुत्वं भवति, आरम्भे अत्र चकारः भवति। तदा तत्र यदा अत्र चकारः भवति तदा श्चुत्वं भवति। तत् शिवः, तस्य स्थाने पुनः सकारः अस्ति इति कारणेन प्रथमवर्णः भवति तच् शिवः। तदनन्तरम् अत्र रूपद्वयं सम्भवति, तच् शिवः तच् शिवः। यदा अत्र तवर्गः भवति तदा स्मर्तव्यम् अत्र श्चुत्वसन्धेः प्रसङ्गः अपि आयाति। तदा रूपमेवं भवति तच् शिवः। तदा अत्र छत्वमपि आयाति विकल्पेन। तदा यदि न भवति तर्हि तच् शिवः इति रूपं भवति। यदि छत्वं भवति तर्हि तत् शिवः इति विकल्पेन तच् शिवः तच् शिवः इति रूपद्वयमपि भवति। अत्र पुस्तके छत्वसन्धिप्रसङ्गे द्वितीयम् उदाहरणमस्ति तद् श्लोकः। तत् श्लोकः आरम्भे श्चुत्वं भवति, अनन्तरं छत्वं भवति। उत् श्वासः इति तृतीयम् उदाहरणमस्ति। अत्र आरम्भे तकारस्य स्थाने चकारः भवति, अनन्तरं छत्वमपि भवति। उत् श्वासः उच्छ्वासः। विट् शङ्करः। अत्र प्रथमक्षरं टकारः अस्ति, तदनन्तरं शकारः अस्ति, अतः अत्र शकारस्य स्थाने छकारः भवति। विट्छङ्करः, विट्छङ्करः। वाक्शस्त्रं, वाक्छस्त्रम्। अत्र प्रथमाक्षरानन्तरं शकारः अस्ति इति कारणेन सकारस्य स्थाने छकारः भवति। अत्र स्मर्तव्यम् अत्र एतस्य विकल्पेन शकारः अपि रूपं भवति। तत् श्रुत्वा, तत् श्रुत्वा, तत् शीलं, तत् शीलं। बृहत् शकटं, बृहत् छकटं। महत् शस्त्रं, महत् छस्त्रं। मृत् शकटिकं, मृत् छकटिकं। गच्छत् छात्रः, गच्छत् छात्रः। अभवत् शिवम्, अभवत् शिवम्। अत्र सर्वत्र अपि छत्वसन्धि जातमस्ति। आरम्भे प्रथमाक्षरमस्ति, तदनन्तरं शकारः अस्ति इति कारणेन सर्वत्र शकारस्य स्थाने छकारः जातः अस्ति। अग्रे उदाहरणमस्ति श्रीमत् शरच्चन्द्रः, श्रीमत् शरच्चन्द्रः।
नटद् शङ्करः, नटत् शङ्करः, सत् शीलं, सच्छीलम्। अत्र सर्वत्रापि छकारः जातः अस्ति शकारस्य स्थाने, यतः प्रथमं व्यञ्जनं सर्वत्रापि अस्ति तकारः इति कारणेन अत्र सर्वत्र छत्वम् अस्ति। अग्रे यः अभ्यासः दत्तः अस्ति पुस्तके, तत्र व्यञ्जनसन्धिसन्दर्भे सर्वविध अभ्यासाः दत्ताः सन्ति। अतः यद् वयं पठितवन्तः तदेव वयं पुनः एकवारं स्मरिष्यामः। अत्र वयं पश्यामः व्यञ्जनसन्धिविषये आरम्भे वयं श्चुत्वसन्धिं दृष्टवन्तः। तत्र श्चुत्वसन्धौ आरम्भे पूर्ववर्णे यदि सकारः अथवा तकारः अस्ति, तेन यदि शकारस्य अथवा चवर्गस्य योगः अस्ति तर्हि सकारस्य अथवा तवर्गस्य स्थाने शकारः अथवा चवर्गः भवति। एतत् क्रमशः भवति। एतत् सवर्णसाम्यमपि भवति। तथैव यदि सकारस्य अथवा तवर्गस्य सकारेण अथवा तवर्गेन सह यदि शकारस्य अथवा टवर्गस्य योगः अस्ति तर्हि शकारः अथवा टवर्गः भवति सकारस्य स्थाने अथवा तवर्गस्य स्थाने। एतदेव श्चुत्वं ष्टुत्वं। यदि शकारटवर्गाभ्यां योगः अस्ति तर्हि ष्टुत्वं, यदि शकारचवर्गाभ्यां योगः अस्ति तर्हि श्चुत्वम्। एतावत् अत्र स्मर्तव्यम्। वर्गीयव्यञ्जनं यदि पूर्ववर्णे अस्ति वर्गीयव्यञ्जनं, किन्तु ङ ञ ण न म इत्येतानि अक्षराणि विहाय वर्गीयव्यञ्जनं यदि पूर्ववर्णे अस्ति, परवर्णे यदि ह्रस्ववर्णः अथवा मृदुव्यञ्जनम् अथवा किमपि नास्ति तथापि तत्र तृतीयवर्णः भवति। इत्युक्ते चष् भवति। जष् इत्यस्य अर्थः तृतीयवर्णः भवति। वर्गीयव्यञ्जनस्य अनन्तरं यदि ह्रस्व अथवा मृदुव्यञ्जनम् अथवा किमपि नास्ति, केवलं पदमस्ति, तर्हि तृतीयवर्णः भवति। यदि पूर्ववर्णः वर्गीयव्यञ्जनम् अस्ति, तदनन्तरं कर्कषव्यञ्जनम् अस्ति, इत्युक्ते तत्र वर्गस्य प्रथमक्षरं द्वितीयक्षरं, तर्हि तत्र प्रथमवर्णः एव भवति। प्रथमवर्णस्य नाम संस्कृतेन चर् इत्यपि उच्यते। यदि वर्गीयव्यञ्जनस्य अनन्तरं परवर्णे अनुनासिकः अस्ति तर्हि तत्र अनुनासिकः भवति। नाम य ङ य न न म इति अनुनासिकः एव भवति, पञ्चमक्षरं भवति इति तात्पर्यम्। यदि पदान्त मकारः अस्ति, संस्कृतशब्दस्य अन्ते यदि मकारः अस्ति, तदनन्तरं वर्गीयव्यञ्जनम् अस्ति, तर्हि एतस्य मकारस्य स्थाने अनुस्वारः लेखनीयः इति अनुस्वारसन्धिः। यदि पदस्य अन्ते नास्ति, एवमेव यदि अनुस्वारः अस्ति, संस्कृतशब्दः अस्ति, तत्र अनुस्वारः अस्ति, अनुस्वारस्य अनन्तरं वर्गीयव्यञ्जनम् अस्ति, यत्किमपि वर्गीयव्यञ्जनम् अस्ति, तर्हि तत्र परसवर्णः भवति। इत्युक्ते यत् वर्गीयव्यञ्जनम् अस्ति तस्य एव अन्तिमम् अक्षरं भवति। यदि ककारः अस्ति तर्हि तस्य अन्तिमव्यञ्जनं भवति, यदि चवर्गः अस्ति तर्हि तस्य अन्तिमं भवति। एवम् एतस्य नाम भवति परसवर्णः। यदि आरम्भे तृतीयवर्णः अस्ति, पूर्ववर्णे यदि तृतीयवर्णः अस्ति, तदनन्तरं परवर्णे यदि हकारः अस्ति, तर्हि पूर्ववर्णस्य सवर्णः भवति।
किन्तु एतद् विकल्पेन भवति। अत्र विकल्पः भवति इत्युक्ते हकारः अपि भवति, विकल्पः अपि भवति। इत्युक्ते अत्र चतुर्थवर्णः भवति। चतुर्थवर्णः अपि भवति। अत्र यदि आरम्भे प्रथमवर्णः अस्ति, तदनन्तरं यदि शकारः अस्ति तर्हि तस्य शकारः अपि भवति, छकारः अपि भवति। एतस्य सकारस्य स्थाने छकारः अथवा शकारः भवति। तो अत्रापि विकल्पः अस्ति, रूपद्वयमपि भवति। अन्यत् वयम् एकं ज्ञातवन्तः आस्म, ङमुट् सन्धिः। इत्युक्ते ङ न न इत्यस्य आगमः भवति, मध्ये आगच्छति इति तात्पर्यं। यदि पूर्ववर्णे ह्रस्व ङ अथवा ह्रस्व अक्षरपूर्वकः ङ अथवा न अस्ति, तदनन्तरम् अपि ह्रस्ववर्णः अस्ति, तर्हि तेषां मध्ये ङ अथवा न इति आगच्छति। तदा एतस्य द्विवारं, सर्वस्य द्विवारं लेखनं भवति, द्वित्वं भवति इति तात्पर्यं। पुस्तके विद्यमानम् अभ्यासं वयम् एतान् सर्वान् नियमान् मनसि निधाय वयं तत्र अभ्यासं करिष्यामः। अस्मिन् पाठे यः अभ्यासः दत्तः अस्ति तत्र सर्वेषां नियमानां मिश्रणम् अस्ति। यथा प्रथमसन्धिः अस्ति अहं करोमि, अहं करोमि इति अस्ति। अत्र पदान्तः अनुस्वारः अस्ति। तत्र तदनन्तरं वर्गीयव्यञ्जनम् अस्ति ककारः, अतः तत्र पर सवर्णसन्धिः अस्ति। ककारस्य सवर्णः ङ इति जातः अस्ति, पर सवर्णसन्धिः। अत्र विकल्पः अपि अस्ति, वयं पूर्वं पठितवन्तः। अतः अहं करोमि इति एकं रूपं भवति, अहं करोमि इति द्वितीयरूपमपि भवति। एवमेव द्वितीय उदाहरणमस्ति सच्चित्, सत् चित्। अत्र आरम्भे तकारः अस्ति, तेन सह चकारस्य योगः अस्ति। यदि एवं भवति तवर्गेन सह चकारस्य योगः, तर्हि कः सन्धिः भवति? श्चुत्वसन्धिः भवति। इत्युक्ते तकारस्य स्थाने चकारः भविष्यति। अतः सत् चित् सच्चित् इति। एवमेव वयम् एतस्मिन् अभ्यासे भिन्नभिन्न उदाहरणानि सन्ति, भिन्नभिन्ननियमः अपि अस्ति। वयम् आत्मनः परिशीलनं कुर्मः, अनन्तरम् उत्तरमालातः वयं तस्य मेलनमपि करिष्यामः। द्वितीय उदाहरणमस्ति, अत्र भिन्नरूपं पृथक् करणीयम् इति अस्ति। सङ्ग्रहः, संस्कृतं, सङ्गतिः, सन्देशः इति अस्ति। सङ्ग्रहः, संस्कृतं, सङ्गतिः, सन्देशः इति चत्वारि रूपाणि सन्ति। अत्र सङ्ग्रहः, सङ्गतिः, सन्देशः इत्यत्र सर्वत्र अपि परसवर्णसन्धेः उदाहरणमस्ति। किन्तु संस्कृतम् इत्यत्र सम् अनन्तरं सकारः अस्ति, वर्गीयव्यञ्जनं नास्ति, सकारः अस्ति। अतः एतत् रूपं पृथक् भवति। एवमेव अन्येषु उदाहरणेषु अपि वयम् एतादृश पृथक्विधरूपं वयं पृथक् स्थापयामः। पुनः उत्तरमालातः वयं मेलयिष्यामः। अग्रे भवन्तः एतम् अभ्यासं कुर्वन्तु। नीचे लिखे गए पदों का चतुर्थ उपयुक्त पद लिखिए। अत्र एतस्मिन् अभ्यासे यथा बालिकाः सप्त इति अस्ति, बालिकाः सप्त। अत्र पूर्ववर्णे सकारः अस्ति, तदनन्तरं तस्य सकारेण सह योगः अस्ति, अतः तत्र च्युत्वसन्धिः भवति। सकारतवर्गाभ्यां योगे यदा सकारस्य अथवा चवर्गस्य योगः भवति तदा च्युत्वसन्धिः भवति।
यथा अत्र श्चुत्व अस्ति तथैव कन्याषोडश इत्यत्र कः सन्धिः अस्ति इति रिक्तस्थानं दत्तमस्ति। कन्याषोडश अत्र शकारस्य योगः अस्ति इति कारणेन कन्याश् इति अत्रापि कन्यास् इति दन्तसकारस्य मूर्धन्यशकारः भविष्यति। यतः मूर्धन्यशकारस्य योगः अस्ति, अतः अत्र ष्टुत्वम् इति वयं लिखामः। एवमेव रामं वन्दे इत्यत्र अनुस्वारसन्धिः अस्ति। यतः पदान्तमकारः अस्ति, तदनन्तरं वर्गीयव्यञ्जनम् अस्ति इति कारणेन वयं तत्र अनुस्वारं लिखामः। अत्र अनुस्वारसन्धिः अस्ति। तथैव तल्लयः इत्यत्र अत्र पूर्वसवर्णः अस्ति। तल्लयः, तत् लयः, तल्लयः। अत्र लकारः इति यः परवर्णः अस्ति तस्य एव सवर्णः लकारः इति जातः अस्ति, अतः अत्र परसवर्णः अस्ति। एवमेव अन्येषु उदाहरणेषु वयं विलिख्य पुनः उत्तरमालातः वयं मेलयित्वा आत्मनः परीक्षणं कर्तुं शक्नुमः। चतुर्थ अभ्यासः अस्ति, किञ्चित् भिन्नप्रकारेण अस्ति। उत् इति अस्ति, अनन्तरं चलनम् इति अस्ति। अत्र तकारः पूर्ववर्णः अस्ति, तदनन्तरं चकारः इति अस्ति। चकारेण सह अत्र एतस्य योगः अस्ति, अतः अत्र पूर्ववर्णस्य चकारः इति भविष्यति। अतः उत् चलनम् उच्चलनम् इति अत्र श्चुत्वसन्धिः अस्ति। तथैव उत् हविः इति इदानीं हकारः आगतः अस्ति, अतः अत्र इदानीं पूर्ववर्णस्य सवर्णः भवति। इत्युक्ते अत्र चतुर्थवर्णः भविष्यति। तदा त थ द ध चतुर्थवर्णः धकारः भवति, किन्तु अत्र हकारस्य स्थाने सः धकारः भवति, अतः उत् हविः उद्धविः अत्र पूर्वसवर्णः भवति। एवमेव अन्येषु उदाहरणेषु वयम् अभ्यासं कुर्मः। पञ्चमः अभ्यासः अस्ति, अत्र मेलनं करणीयमस्ति। अत्र पतत् डमरूकम्, अत्र इदानीम् आरम्भाक्षरं तकारः अस्ति, तदनन्तरं डमरूकम् इत्यत्र डकारः अस्ति। अत्र इदानीं तकारेण सह डकारः इति यः टवर्गः अस्ति तस्य योगः जातः अस्ति, अतः पूर्वतन तकारस्य स्थाने अत्र टवर्गस्य सवर्णः भविष्यति, तदा अत्र ष्टुत्वसन्धिः भवति, पतड्डमरूकम्। एवमेव वयम् अन्यान् मेलयामः, आत्मनः परीक्षणं च कुर्मः।